नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् दशकम् इव क्षीराब्धिमथनौ कूर्मावतार दुर्वासा सुरवनिदाप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूय नागेन्द्रप्रदि मृदिते शशापशक्रं शापेन प्रथितजरे धनर्जरेन्द्रे देवेष्वप्यसुरजिदेषु निष्प्रभेषु शर्वाद्या कमलजमेत्य सर्वदेवा नर्वाणप्रभवसमं भवन्तमापू ब्रह्माद्यै स्तुतमहिमाचिरं तदानीं प्रादुक्षन् धाम्ना हे देवा दिदिजकुलैर्विधाय सन्धिं पीयूषं परिमथदेति पर्यशास्त्वं सन्धानं कृतवदि दानवै मन्धानं नयदि मदेन मन्दराद्रिं भ्रष्टेस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पयपयोधौ आधाय द्रुतमध वासुकिं वरत्रां पाधोऽधौ विनिहित सर्वबीजले प्रारब्धे मदनविधौ सुरासुरैस्तैर्व्याजात्वं भुजगमुखे करोसुरारीन् शुप्ताद्रौ शुभिदजलोदरे तदानीम् दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यधितमेषु तत्प्रियैषी प्राणैषि कमढधनुं कठोरपृष्ठां वज्रादिस्थिरतरकर्परेण विष्णो विस्तारात् जनेन अम्भोधे कुहरगतेन त्वं नर्मग्नं क्षिदिधरनाथमुन्निने उन्मग्ने झटिति तदा धराधरेन्द्रे नर्मे धुर्दृढमिह सम्मदेन सर्वे आविश्य द्विदयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न उद्दामभ्रमणजवो न मद्गिरीन्द्र अन्यस्तैगस्थिरधरहस्तपङ्गजन्त्वा अभ्रान्दे विधिगिरिशादय प्रमोदातुभ्रान्दा नुनु उरुपातपुष्पवर्षा दैत्यौखे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्या किल देववारिवाः प्रावर्षन्नमरगणान्न न मरगणान्न दैत्यसङ्घान् उद्भ्राम्यद्बहुधिमिनक्रचक्रवाळे तत्राब्धौ चिरमधितेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराज सम्राजन् पवनपुरेश पाहिरोगादि